धीरास्तस्मिन् हतस्तद्भुवनानि विश्वा यो देवेभ्य आतपति यो देवानां पुरोहितः रुधो यो देवेभ्यो धातो नमो रुदाय ब्राह्मये ऋतम् ब्राह्मम् जनयन्तो देवा अग्रे तद्ब्रुवन्न यस्त्वैवम् ब्राह्मणो व्रियादस्य देवा अशन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्या बहोरादरे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् मा षण्मिघाणामयिखाणा सर्वलोकम् मयिखाणा ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरूपधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरुव्रजाभ्योभयन्नः पशुभ्यः सर्वेकां वा एकं वेदानाग्मरसोदत्सां सर्वेकामे वैनमे तद्वेदानाग्मरसेनाभिषिञ्चते ॐ शान्तिः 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 सुशान्तिर्भवतु।